നാരായണ നാരായണീയം ദശകം ഇരുപത്തി ഒമ്പത് അമൃതഹരണവും അസുരനിഗ്രഹവും ഹരത്സൂ दैत्येषु तान् शरणाननुनीय देवान् सद्यस्तिरोदिर देव भवत्प्रभावात् उद्यत्स्वयोद्यकलहादिति चाबभूवुः श्यामाम् रुचाभि वयसाभि तनुम् तदानीम् प्राप्तोऽसि तुङ्गकुजमण्डलभङ्गुराम् त्वम् परिमुच्य सर्वे कृष्णाकुलाः प्रदीययुः त्वद्रोजकुम्बे का त्वम् मृगाचि विभचस्व सुदामि मामिति आरूढरागविवसानभिराचतो मून् विश्वस्य दे मयि कदम् कुलडास्मि दैत्याः इत्यालभन् अपि मोदात्सुधा कलसनेषु दधत्सु सा त्वम् दुच्चेष्टिदं मम सह ध्वमिति ब्रुवाणा देवदैत्या लीलाविलासगदिभिः समदाः सुदाम् ताम् अस्मा सुयम् प्रणयनीति असुरेषु तेषु समाप्य सुदां सुरेषु त्वं भक्तलोगवशगो निचरूपमेत्य स्वर्भानुमर्द परिपीदसुदं सुदम् व्यलावीः त्वत्थः सुदा हरणयोग्य फलम्परेषु दत्त्वा गदे त्वयि सुरैः खलु व्यगृह्णन् घोरेदमुर्चिरणे बलिदैत्यमाया व्यामोहिदे सुरगणे तुमिहा विरासीः तुङ्कालनेमि मदमालि जगन्धः शक्रो जघान बलिजम्बवलान् सपाकान् शुष्कार्द्रदुष्करवदे नमुचौचलूने ेन नारदगिरान् अरुणोरणम् त्वं योषा बभुर्दनुजमोहनमाहितम् ते श्रुत्वा विलोकनकुतूहलवान्मगेशक बूधैः समम् गिरिजया च घटफदम् ते श्रुत्वा ब्रवीत् अभिमदम् त्वमदो विद्भिरोदाः आरामसीमनि च कन्दुकखादलीला लोलायमाननयनाम् खमनीम् मनोज्ञाम् त्वामे च वीक्ष्य विगलध्वसनाम् मनोभू वेखादनङ्गरिपुरङ्ग समालिलिङ्ग भूयोऽपि विद्रुतवतीम् उपधाव्य देवो वीर्यप्रमोच विकसत् परमातबोध त्वन्मानिदः तव महत्त्वमुवाच देव्य तत्तादृशस्त्वमववाधनिकेदनाद नारायण अखिल गुरो भगवन्नमस्ते हरे कृष्णा गुरुवायुरप्पा नारायण नारायण नारायणा सर्वत्र गोविन्दनाम गोविन्दा गोविन्द गोविन्द